हेमाङ्गदः वर्तते तस्य वर्णनं सुनन्दया विधीयते। तत्र 54 श्लोकः गतदिने विचारितः। इदानीं 55तमः श्लोकः वर्तते। अस्ति ज्याघातरेखे अयं हेमाङ्गदः बिभर्ति धारयति। कीदृशः स हेमाङ्गदः वर्तते तो सुभुजः शोभनौ भुजौ यस्य सः। भुजयोः शोभनत्वं नाम किं वर्तते तो शोभनत्वं वर्तते तीनत्वं सारवत्वं आजानुलम्बित्वं। शोभनत्वम् अस्ति तो सुभुजः। पुनः कीदृशः अयं वर्तते तो पुरोगः। पुरः यः गच्छति अग्रे यः गच्छति तो अग्रगामी यः भवति स श्रेष्ठः भवति। तो पुरोगः। केषां पुरोगः तो चापभृतां। ये चापम धनुः बिभ्रति ते चाप धृतः। क्विप्रत्ययान्तः एष शब्दः। तो चाप भृतां धनुर्धारिणाम् अग्रगामी अर्थात अग्रगण्यः श्रेष्ठः। अयं सुभुजः बिभर्ति। किं बिभर्ति तो ज्याघात रेखे ज्यायाः प्रत्यञ्चायाः यः आघातः जातः तस्य आघातस्य या रेखा वर्तते चिह्नं वर्तते तो रेखा रेखे रेखाद्वयं बिभर्ति। केन बिभर्ति तो भुजाभ्यां बिभर्ति। तस्य भुजौ स्तः तो भुजाभ्यां ज्याघात रेखा अत्र वर्तते और अत्रापि ज्याघात रेखा अस्ति। तो ज्याघात रेखे रेखा रेखे लेखे बिभर्ति। तो एवं कल्पयन्तु यदि वामे हस्ते धनुः अस्ति और प्रत्यञ्चाम् आकर्षति तर्हि ज्यायाः प्रत्यञ्चायाः आघातः अस्मिन् वाम भुजे भविष्यति। पुनश्च यदा दक्षिण हस्ते धनुः अस्ति एवं प्रत्यञ्चाम् आकर्षति तदा ज्यायाः आघातः अत्रापि भवति। एतेन किं वस्तु ध्वन्यते तो अयं सव्यसाची अस्ति। वामेनापि करेण शरान् मोक्तुम् अयं समर्थः वर्तते। द्विवचनेन एतद् ध्यायते। तो ज्याघात रेखे भुजाभ्यां बिभर्ति। तत्र कल्पना क्रियते कि एते द्वे रेखे स्तः। तो रेखा जा भवति आघाते न जः व्रणः भवति व्रणानन्तरम् एकं चिह्नं भवति तत् चिह्नं भवति कृष्णवर्णं। घाव सूख जाता है तो काला हो जाता है। तर्हि द्वे पद्धति इव द्वौ मार्गौ एव। पद्धति शब्दः मार्गवाचकः। पदभ्यां यत्र हन्यते
गम्यते सा पद्धतिः मार्गः। अत्र हन धातु वर्तते, तो हिंसा अपि अर्थः वर्तते, गतिः अपि अस्य अर्थः भवति। किन्तु गति रूपे अर्थे स्वतंत्र रूपेण हन धातोः प्रयोगः न भवति। यदि कश्चित् कविः हन्तेः प्रयोगं गमनार्थे करोति तर्हि तत्र असमर्थत्व दोषः भवति, यथा कुंजम हन्ति त्रिशोदरी। तो गत्यर्थे केनचित् शब्देन सहैव समासादो भवति। अत्र पद्धति शब्दः, तो पद्धति माने द्वौ मार्गौ इव, तो द्वे पद्धति केषां, तो मार्गः यः भवति तो मार्गेण केचित् चलन्ति। तर्हि यत्र कथयति अत्रापि मार्गे इव मार्गः इव रेखा अस्ति, मन्ये मार्गः अस्ति, रोड अस्ति, अत्रापि मार्गः वर्तते। तो अत्र काः चलन्ति, केषामयं मार्गः, मार्गद्वयं केषां वर्तते, तर्हि कथयति बन्दी रिपुस्त्रियां, रिपोः रिपूणां शत्रूणां याः स्त्रियः सम्पदः सन्ति ताः सम्पदः एवं काश्चन सम्पदः अनेन मार्गेण अस्य पार्श्वे आगच्छन्ति। पुनः काश्चन सम्पदः अनेन मार्गेण आगच्छन्ति। तो रिपुस्त्रियाम् आगमनस्य यौ द्वौ मार्गौ, तौ मार्गौ इव द्वे रेखे अयं बिभर्ति। तो रिपुस्त्रियां काशां, तो बंदीकृतानां इव, बंदीकृतां हाँ, रिपुस्त्रियां, या रिपुस्त्रियः बंदीकृता स्वायत्तीकृता सन्ति। तो बंदीकृतानां रिपुस्त्रियां द्वे पद्धति इव। कीदृशे पद्धति तो सांजनवाष्पसेके अंजनेन सहितानि यानि सन्ति वाष्पानि, वाष्पं भवति अश्रु, तो अंजन सहितानि अश्रूणि सन्ति रिपुस्त्रियां। रिपुस्त्रियः स्वाश्रयं त्यक्त्वा अस्य पार्श्वे आगच्छन्ति तर्हि ताः क्रन्दन्ति। और रिपुस्त्रियां नायिका स्वरूपाणां रिपुस्त्रियां नेत्रयोः कज्जलः अस्ति। तो यदा ताः क्रन्दन्ति, जिसे आप बंदी बनाएंगे जिन स्त्रियों को, वो रोती हुई आएंगी आपके पास। तो रिपुस्त्रियः क्रन्दन्त्यः आगच्छन्ति, तो तासां रिपुस्त्रियां अश्रूणि पतन्ति और अश्रुषु कज्जलस्य कृष्णरागः अपि मिलितः भवति। एवं अंजनेन सहितानि यानि सन्ति अंजनवाष्पानि, अंजन मिश्रितानि अश्रूणि, तेषां वाष्पानां सेकः यभिषेकः। तर्हि एवं जातम् अंजनवाष्पसेकः, अंजनवाष्पसेकः। और अंजनवाष्पसेकेन सह वर्तेते इति सांबुज सांजनवाष्पसेके, सांजनवाष्पसेके पद्धति इति द्विवचनान्तं तस्यैव विशेषणं वर्तते। अनेन किं जातं कि ज्याघात रेखा द्वयं यत् अस्ति तद् वस्तुतः मन्ये कि आग बलात् माने बंदी क्रियमाणानां रिपुस्त्रियां द्वौ मार्गौ अस्ताः। जयोः मार्गयोः
रिपुस्त्रियां कज्जलेन मिश्रितैः वाष्पैः सेकः कृतः वर्तते ययोः मार्गयोः। तो एतादृशः अयं राजा वर्तते, महाशूरः महावीरः सव्यसाची अस्ति। तर्हि एतादृशः हेमाङ्गदः त्वया कथं न वर्णीयः? तो पद्धति इव मार्गे इव अत्र कः अलङ्कारः स्वीकरणीयः? उपमानं यत्र कल्पितं भवति तत्र कः अलङ्कारः स्वीकरणीयः इति भवति विचारः। यथा अस्ति रसगंगाधरे यत् कपोलात् तना भोगे पतन भाति कपोलात् कुटिलोलकः। कुटिलः अलकः यः वर्तते सा नायिकायाः तना भोगे पतन् अस्ति। स कीदृशः प्रतीयते? तजत् शशांक बिंबतो मेरो लंबमान योरगः। इस चंद्रमंडलात् मन्ये मेरु पर्वते कश्चन कृष्णः उर्गः लंबते। तो लंबमान इवोरगः अत्र कः अलङ्कारः स्वीकरणीयः? तर्हि पंडित राजा कल्पितोपमा इति वदति, कल्पितोपमा अपि भवति। किन्तु प्रांशः काव्यप्रकाशकारादयः ये सन्ति तेषां मते उत्प्रेक्षा भविष्यति, यतोहि शशांक बिंबतः लंबमानः उर्गः प्रसिद्धः नास्ति, कल्पितः एव वर्तते। तर्हि कल्पितोपमा अपि भवितुम् अर्हति मतभेदेन एवं उत्प्रेक्षा। तथैव अत्र रिपुश्रियां मार्गः यः अस्ति स मार्गः वस्तुतः प्रसिद्धः नास्ति कि रिपुश्रियः कुतः आगच्छन्ति, अतो अनेन मार्गेण। तो अत्र मार्गत्वम् उत्प्रेक्षितं मन्ये। बन्दीकृतानां रिपुश्रियां एते द्वे रेखे मन्ये मार्गो स्तः पद्धति स्तः। तो जागे जागात रेखे सुभुजो भुजाभ्रम यमात्मनः सद्मनि सन्निकृष्टो सुनंदा वदति अयि इंदुमती तव यः पिता वर्तते रात्रौ शेते तदा तं कः बोधयति? तो बंदी बोधयति। बंदिनः ये सन्ति बंदिनः स्तुतिं गायन्ति, स्तुतिपाठं कुर्वन्ति, एवं च विविधानि माङ्गलिकानि वाद्यानि वाद्यन्ते। तो वाद्यं यत् वर्तते तत् वाद्यं स्तुतिपाठश्च तव पितुः प्रबोधं जनयति, जागरयति वाद्यघोषः। किन्तु अयम् अस्य प्रभावः वर्तते हेमाङ्गदस्य कि समुद्रः एव साक्षात् प्रभातकाले एनं बोधयति। यतोहि समुद्रात् घोषः भवति, स घोषः एव बन्दीव एनं जागरयति। तो अत्र प्रबोधयति अर्णव एव सुप्तम्। अर्णवः एव समुद्रः एव प्रबोधयति यम्। तो यम् हेमाङ्गदं सुप्तं सुप्तं हेमाङ्गदम्। अर्णवः एव समुद्रः एव प्रबोधयति जागरयति। कीदृशः समुद्र कुत्र जागर कुत्र सुप्तं? तो सद्मनि सुप्तं।
स्वगृहे सुप्तम्। कीदृशः अर्णवः? तर्हि अस्ति सन्निकृष्टः, समीपस्थः यः वर्तते। अस्य गृहस्य समीपस्थः समुद्रः वर्तते, यथा पुर्याम् अस्ति समीपस्थः वर्तते समुद्रः। पुनः समुद्रस्य ध्वनिः यः भवति स मन्द्रः भवति। मन्द्रः गम्भीरः, मन्द्रः गम्भीरः, मेघ गर्जनवत् गम्भीरः। तो मन्द्रः यः वर्तते ध्वनिः, मन्द्रश्चासो ध्वनिः, मन्द्रध्वनिः। तो मन्द्रध्वनिना अथवा मन्द्रध्वनिभिः बहुवचने न कर्तुं शक्यते। त्याजितः याम तुर्यः यस्य सः। यामः भवति रात्रेः अन्तिमः प्रहरः। अत्र प्रहरः अन्तिमः अत्र यः वर्तते स अत्र ग्राह्यः भवति। तुर्य शब्देन वाद्यं गृह्यते। तर्हि समुद्रः कीदृशः अस्ति? असौ अपि राजा वर्तते। तर्हि याम अन्तिमे यामे तुर्यध्वनिः भवेत्, किन्तु तुर्यस्य निष्कासनं कृतम् अनेन। तुर्यं यत् वर्तते तत् त्याजितम् अनेन। तो मन्द्रध्वनिभिः त्याजितं या त्याजितः याम तुर्यः। रात्रे अन्तिम प्रहरस्य तुर्यं वाद्यं यद् भवति, वाद्यघोषः तेन त्यक्तं भवति। माने समुद्र ने कह दिया कि बाजे तुम नहीं बजोगे, मैं अपनी तुम्हारा काम मैं करूंगा, तव कार्यम अहमेव करोमि। तर्हि त्याजितः वाद्यं यत् वर्तते तत् त्याज्यं, माने त्याजितं, न तु स्वयं त्यक्तं। त्याजितं समुद्रेण त्याजितं प्रेरणार्थक क्रिया वर्तते। पुनः कीदृशः अस्ति? तत्प्रसादवातायन दृश्यवीचिः। प्रसादस्य भूभुजां भवनं प्रासादः उच्यते, धनिकानां भवनं हर्म्यम् उच्यते। तयं राजा वर्तते। तो प्रसादस्य वातायनानि यानि सन्ति, तैः वातायनैः तेभ्यः वातायनेभ्यः दृश्याः सन्ति, दर्शनीयाः सन्ति बीचयः, तरङ्गाः। यस्य सः अर्णवः एनं स्वसद्मनि सुप्तम् एनं प्रबोधयति। समुद्रः एव प्रबोधयति। तो वस्तुतः किं समो समुद्रः हेमांगदं प्रबोधयितुं गर्जति? एतत्तु नास्ति। समुद्रस्य घोषः भवति, किन्तु अत्र उत्प्रेक्षा क्रियते यत् मन्ये समुद्रः एव एनं जागरयति। अत्र उत्प्रेक्षावाचकः शब्दः नास्ति, इव मन्ये इत्यादि। तर्हि वाच्यापि उत्प्रेक्षा भवति, प्रतीयमानापि उत्प्रेक्षा भवति। साहित्य दर्पणे निर्णीतं वर्तते। तो प्रबोधयति इव इति इव पदम् अत्र योज्यम्। अतः अत्र प्रतीयमाना उत्प्रेक्षा वर्तते। यतो हि लोकजीवने समुद्रेण स्वघोषद्वारा कस्यचित् राज्ञः वाद्यवत् प्रबोधनं कर्तुं न शक्यते। वस्तुतस्तु समुद्रस्य तादृशः घोषः, गम्भीरः घोषः भवति, स्वयमेव जागर्ति। कश्चित् स्वयमेव जागर्ति, समुद्रः न जागरयति। तब प्रबोध प्रेरणा कर्तृत्वम् अत्र उत्प्रेक्षितं वर्तते। यमात्मनः सद्मनि सन्निकृष्टो मन्द्रध्वनिर्याजितयाम तुर्यः प्रसादवातायन दृश्य
विहरपुरासे तीरेषु कालीवनमर्मरेषु दीपान्तराणि अरे हरि इंदुमती अनेन सार्धम अनेन हेमांगदेन सह त्वं विहर विहारं कुरु कुत्र त अम्बुरासे तीरेषु समुद्रस्य तीरेषु विहारं कुरु समुद्रस्य तीराणि कीदृशानि सन्ति तत्ताली वनमर्मरेषु तालीनां ताडवृक्षाणां यत् वनं वर्तते तत्तालीनां यत् वनं तस्य मर्मरः मर्मर शब्दः अत्र अनुकरणात्मकः वर्तते यथा शुष्कः तालवृक्षः यदि कम्पते तो खट् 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 इति भवति एवं पत्राणि यदि यथा सन्ति तो पत्रोपरि यदि चल्यते तदापि यह ध्वनि आगच्छति तो मर्मर भवति मर्मर मर्मर तो अनुकरणात्मकः एषः शब्दः यथा उत्तरनाम चरिते अस्ति झण झणित कंकण कोणित किंकिनिकं धनुर् तो झण झणित इति झण झण इति अनुकरणात्मकः शब्दः ततः एव धातुः निर्मितः नाम धातुः तथैव अत्र मर्मर शब्दः अस्ति तर्हि मर्मरः इत्यनेन मर्मर रूपः अव्यक्त ध्वनि रूपः अर्थः भवति किंतु अत्र ध्वनिमति प्रयुक्ता मर्मर ध्वनि वाला अर्थ है इसका मर्मर ध्वनि नहीं मर्मर हाँ मर्मर ध्वनि वाला मर्मर तो तीर नहीं हो सकता तो हाँ तो अत्र मल्लिनाथः एव लिखितवान् अत्र मर्मर शब्दः गुणिपरः मर्मर शब्दः गुणः अस्ति और सब मर्मर शब्दः यस्मिन् वर्तते स गुणि तो तालीनां वनस्य मर्मरध्वनयः यत्र सन्ति तादृशेषु तीरेषु त्वं विहर तर्हि यदि अनेन सह विहर्तव्यं तर्हि समुद्रवातेन श्वेत कणा भवन्ति पसीने आने लगते तर्हि श्वेतलवाः भविष्यन्ति किंतु तत्र मरुत् यः वर्तते स मरुति एव आगत्य तव स्वेदलवान् अपाकरिष्यति तो मरुत् यः वर्तते सोऽपि सुगन्धितः वर्तते यथा स द्वीपान्तरात् आगच्छति लङ्का इत्यादितः द्वीपान्तरात् आगच्छति और यत्र लवङ्ग पुष्पाणि भवन्ति लवङ्ग वृक्षाः सन्ति अतः लवंग वृक्ष संपर्केण अयम एते मरुतः एकः एव वातः नास्ति मरुतः सन्ति तो अन्य द्वीपं द्वीपान्तरं तो द्वीपान्तरात् आनीतानि यानि लवंग पुष्पाणि तैः नहीं द्वीपान्तरात् आनीतानि लवंग पुष्पाणि यैः तैः मरुद्भिः इत्यस्य विशेषणं वर्तते तो द्वीपान्तरानीत लवंग पुष्पैः मरुद्भिः अपाकृत स्वेदलवा अपाकृतः या अपाकृताः स्वेदलवाः स्वेदकणाः यस्या सा त्वम् अनेन सार्धम् अम्बुराशेः हाँ वही है लौंग जिसको कहते हैं लवंग सुगंध होती है क्या उसमें? हाँ लवंग के पुष्प है फूल है लवंग में ही सुगंध होता है सुगंध होती है खाने में कड़वाहट और पुष्प है पुष्प एवमपि भवति यदा मुखे दुर्गन्धः भवति त लवंगं गृहीत्वा गच्छन्ति
अनीन साधम विहरांगुरासे ये संसारी वन वन मरेषु द्वीपांतराणि तरम मुरसे तो सुनंदा एवं वदति किम यत्र शुष्कताल वृक्षा खड़खड़ खड़खड़ कुर्वन्ति पुनः उष्मापि भवति प्रस्वेदकणापि भवन्ति भवतु नाम वातः अपि प्रचलति तर्हि किं करणीयम् अयं राजा तु गुणवान् अस्ति किंतु मन्ये अग्रिमात् श्लोकात् प्रतीयते स रूपवान् न आसीत् अग्रे अस्ति प्रलोभितापि प्रलोभिता सुनन्दया ईदृशी वर्तते किंतु आकृति लोभनीया आकृत्या एव लोभयितुं या शक्यते यस्याः आकृति या आकृतिं दृष्ट्वा लुब्धा भवति तो अस्ति कि प्रलोभिताप्याकृति लोभनीया तस्माद् भावर्तत दूरदृष्टा विनीये लक्ष्मी प्रतिकूलदेवा। तो सा विदर्भ राजा वरजा विदर्भ राजा यः वर्तते भोजः तस्य अवरजा मने अनुजा अनुजा भगिनी अस्ति इंदुमती तो विदर्भ राजस्य अवरजा या वर्तते लघु भगिनी या वर्तते सा इंदुमती कीदृशी अस्ति तो आकृति लोभनीया अस्ति तो आकृत्या एव आकारेण एव लोभयितुं योग्या या वर्तते पुनः प्रलोभिता अपि जाता तो प्रलोभिता सत्यपि आकृति लोभनीया सा तस्मात् अपावर्तत तस्मात् अपावर्तत अपागच्छत् दूरे अभवत् सा अत्र तस्मात् दूरगमने हेतु कः वर्तते तो हेतु वर्तते आकृति लोभनीयत्वम् एतेन प्रतीयते आकृति लोभनीय माने आकृति हेमांगदस्य तथा न आसीत् येन आकृत्या एषा लोभनीया आकर्षणीया भवति तर्हि एषा या वर्तते सुनंदा तया सुनंदया एषा आकृति लोभनीया इंदुमती हेमांगतस्य समीपं नीता कि हेमांगदम् एषा वृणुयात् दूरात् आकृष्टा दूरतः अन्येभ्यः राजभ्यः ताम् आकृष्य सुनंदा हेमांगदस्य पार्श्वे नीतवती तो दूरकृष्टा एषा वर्तते तथापि एषा अपावर्तत यतो हि आकृति लोभनीया एषा वर्तते तो दूरात् अपगमने अत्र हेतु वर्तते आकृति लोभनीयत्वम् इंदुमत्याम् इदं विशेषणं हेतुत्वेन प्रयुक्तं तो काव्यलिंगं भवितुम् अर्हति अत्र पुनः उपमा दीयते कि कश्चित् भाग्यशाली लक्ष्मीं बहु दूरतः कर्षति कि इदानीं मम अकाउंट मध्ये आगमिष्यति बहु प्रयत्नं स कृतवान् इदानीम् आगच्छति पुनः पश्चात् जातं सूचनायाता एकमपि पणकं न लप्स्यते तो दूरात् आकृष्टा बहुत प्रयत्नेन आसादिता समीपं प्रापितापि लक्ष्मीः परावर्तते कस्मात् तो दुर्भाग्यवशात् यत्ने कृतेपि यदि न सिद्ध्यति तो गोत्र दोषः इति वर्तते तो गोत्र दोषः इत्यत्र
विद्वांसः कथयन्ति अत्र अर्थात् यत्नेकः दोषः अस्ति स विचारणीयः यत्नेकः योतः येन आगतापि स तो प्रतिकूलं दैवं भवति दुर्भाग्यं यत् जन्मान्तर कृतं कर्म भवति तदेव प्रारब्धरूपेण परिणमते। तो यथा नित्या राजनीत्या बहु व्यवहारेण प्रयत्नेन दूरकृष्टायपि लक्ष्मी प्रतिकूल दैवात् प्रतिकूलं यत् वर्तते दैवं भाग्यं तस्मात् अपावर्तते तथैव तया सुनन्दया एवं दूरकृष्टायपि दूरात् आकर्षिता आनीतायपि प्रलोभितापि कि एवं प्रलोभनं दत्तं यत् समुद्रतटे रमणं भविष्यति तव इत्यादि तथापि सा अपावर्तत। तो एतेन प्रतीयते यत् हेमाङ्गदस्य दुर्भाग्यम् आसीत् आगतापि तथा गता तप्रलोभिताप्याकृतिनो वनीया अग्रे पांड्य राजस्य वर्णनं वर्तते। स नागपुरस्य राजा वर्तते। उरगपुर नागपुर इत्यादि मन्ये महाराष्ट्रे भवेत् अथवा यत्र कुत्रापि भवेत्। तर्हि इस छंद में तो बदलेंगे ना नाम, नागपुर नहीं लिखे गोरखपुर लिखे। मोदी जान जाएंगे तो बदल देंगे कल ही कहेंगे प्राचीन परंपरा वगैरह का नाम था। अथ उर्गाख्यस्य पुरस्य उर्गः आख्यायस्य अर्थात नागयाख्या तस्य पुरस्य नाथम देवस्वरूपं नाथम देवेन तुल्यं रूपं यस्य वर्तते तो देवतुल्यः स आसीत् राजा नागपुरस्य राजा। अथ तदनन्तरम् उर्गाख्यस्य पुरस्य देवस्वरूपं नाथम एत्य आगत्य एत्य आंग उपसर्गः येन धातुः वर्तते। एत्य दौवारिकी जा वर्तते द्वारे जा नियुक्ता वर्तते तत्र नियुक्तः तो ठक् प्रत्ययः कृतः द्वारादीनाम् इत्यनेन आगमः कृतः। तद्दौवारिकी द्वाररक्षिका प्रतिहारी सुनंदा निजगाद निजगाद स्पष्टतया जगात व्यक्तम उक्तवती गद व्यक्तायां वाची वर्तते स्पष्टम उक्तवती। काम उक्तवती तो भोज्या ऐसा वर्तते भोज वंशोद्भवा ऐसा वर्तते भोज्या अस्ति। और पूर्वानुशिष्टा पूर्वमेव बहुभिः प्रकारैः अनुशिष्टा ऐसा अस्ति शिक्षिता अस्ति। तो पूर्वानुशिष्टां भोज्यां निजगाद किं निजगाद कि हे चकोराक्षी इतः विलोकया हेमाङ्गतः त्यक्तः तर्हि इतः विलोकया। अत्र पश्य अथोरगाख्यस्य पुरस्य नाथं अत्र कथयति पाण्ड्यो यमंसार्पितलं महारः कीर्ताङ्गरागो हरिचन्दनेन आलादिबालात् परसंसानु समीरसरोवरात्
चकोराक्षी चकोरस्य अक्षिणी इव अक्षिणी यस्या सा च हे चकोराक्षी इतः विलोकया पांड्यः अयम् आया था अयम पांड्या अयम पांड्या वर्तते अत्र लिखति पांडवजनपदात् क्षत्रियात् द्यन् वक्तव्यः द्यन् प्रत्ययः कृतः वर्तते तो मल्लिनाथस्तु व्याकरणम् उल्लिखति एव कोशमपि लिखति पाण्डुजनपदस्य एष शासकः वर्तते तो अयं पांड्यः वर्तते कीदृशः वर्तते तो अंसार्पित लम्बहारः अंशे स्कन्धे अर्पितः अस्ति लम्बः हारः येन तो एवं हारः उपवीताकारेण एवं आसीत् तो अंसार्पित लम्बहारः अंशे स्कन्धे अर्पितः परधृतः लम्बः दीर्घः हारः येन सः पुनः कीदृशः अस्ति तो क्लिप्तांगरागः हरिचन्दनेन हरिचन्दनात्मकं द्रव्यं भवति तो हरिचन्दनेन अंगरागः येन क्लिप्तः तो चन्दनेन क्लिप्तः अंगरागः येन सः माने हरिचन्दनेन वक्षस्थलादिषु लिप्तं तस्य वर्तते एवं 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 और हारः एवं वर्तते तस्स कीदृशः प्रतीयते अद्रिराजः इव पर्वतराजः इव विशाल शरीरः अस्ति पर्वतराजः इव अद्रिराजः इव कीदृशः अद्रिराजः तो बालातप रक्तसानुः बालः यः आतपः भवति प्रभात कालिकः यः सूर्यप्रकाशः भवति तेन उपरक्तं वर्तते सानु श्रृंगम यस्य सः तो सानुभागः यस्य सूर्यस्य प्रकाशेन रक्तः वर्तते और राजा वर्तते स रक्तः वर्तते तो हरिचन्दनेन रक्तचन्दनेन स लिप्तः वर्तते अद्रिराजः यथा विशालः तथा विशालाकृतिः अयमपि वर्तते पुनः अद्रिराजात् नद्यः निर्झराः पतन्ति अत्र तु माल्यं यत् वर्तते स्कन्धात् तत् एवं लम्बमानं वर्तते तो कीदृशः अद्रिराजः इव भाति तर्हि स निर्झरोद्गार इव तो निर्झराणाम् उद्गारः निर्झरोद्गारः और निर्झरोद्गारेण सह वर्तते यः सह वर्तते यः स निर्झरोद्गारः माने निर्झराणां प्रस्रवणेन युक्तः प्रभात कालिक दिनकर प्रभानुरंजितः यः अद्रिराजः हिमालयः वर्तते तद्वत् अयं राजा आभाति अत्र बिंब प्रतिबिंब भावः वर्तते यतो हि निर्झराः ततः पतन्ति अत्र तु माल्यं पतति पर्वतस्यापि स्कन्धः वर्तते एवं अस्यापि स्कन्धः वर्तते पर्वते अर्थात अद्रिराजे तत्र बालातपः पतति अत्र तु हरिचन्दनस्य प्रभा वर्तते तो हिमाद्रि तुल्यः अयम् अन्यः धर्मः न उक्तः एतेन प्रतीयते यं राजा गौरवर्णः हिमाद्रिः यथा भवति कर्पूर गौरः वर्तते हिमकारणात् तथैव अयमपि तथा स्यात् तो उपमालंकारः अस्त्येव अत्र बालातप एवं हरिचन्दन अनयोः बिंब प्रतिबिंब भावः वर्तते पुनः निर्झराणाम् एवं च हाराणां या हारस्य बिंब प्रतिबिंब भावः वर्तते तब बालातपेन रक्ताः अरुणाः सन्ति स्थानवः यस्य और स निर्झरोद्गारः जल प्रवाह स्यन्दनेन सहितः
जः वर्तते अद्रिराजः तद्वत् अयम् अंसार्पितलम्बहारः हरिचन्दनेन कृताङ्गरागः अयं पाण्डुजनपदस्य शासकः एष वर्तते। पाण्ड्योऽयमंसार्पितलम्बहारः कृताङ्गरागो हरिचन्दनेन आभादिबालाद्रिराजः विन्ध्यस्य संस्तम्भयिता सिंधुराजा अयं साधारणः राजा नास्ति। अगस्त्य ऋषिः स्वयं अस्य समीपे आगत्य पृच्छति सुस्नातं त्वया सम्यक् रूपेण स्नानं कृतं न? तो यस्य अगस्त्यः सौस्नातिकः भवति, सौस्नातिकः भवति अगस्त्यः। अत्र मल्लिनाथ लिखति पृच्छतो सुस्नातादिभ्यः इति सूत्रेण ठक् प्रत्ययः भवति कि यम् अहं सुस्नातं भवतः इति पृच्छामि स अस्ति सौस्नातिकः। सुस्नातम् इति च पृच्छति सुस्नातम् एतदस्ति कि अहं यदि कञ्चित् पृच्छामि कि सुस्नातं भवता तदा सुस्नातम् इति अहं पृच्छामि तो अहम् अस्मि सौस्नातिकः। पृच्छतो सौस्नातिकः। स्वागतं पृच्छति स्वागतं स्वागतिकः स्वागतिकः भवति। अगस्त्यः यस्य सौस्नातिकः भवति। इसका मतलब नहाने खाने की व्यवस्था अगस्त्य करते हैं। कीदृशः स वर्तते अगस्त्यः? तो विन्ध्यस्य संस्तम्भयिता, विन्ध्यस्य स्तम्भनकर्ता। तत्र पौराणिकी कथा वर्तते यत् अगस्त्येन दक्षिणस्यां दिशि गन्तव्यं देवकार्यार्थं। तदा मध्ये विन्ध्याचलः उत्थितः आसीत्। स विन्ध्याचलः स्वगुरुम् अगस्त्यं मन्यते, अतः तं प्रणन्तुं स्वशिरः शिरः नतं कृतवान्। तदा अगस्त्येन उक्तम् एवमेव त्वं तिष्ठ यावत् अहं प्रत्यावर्ते। गुरोः आज्ञा तेन शिरसि धृता। विन्ध्याचलस्य अनेकानि शृङ्गानि तथैव अवनतानि जातानि। अगस्त्यः गतः स पुनः न प्रत्यावर्तत। तो विन्ध्यस्य संस्तम्भयिता एषः वर्तते। पुनः कस्य विन्ध्यस्य? तो महाद्रे महान् यः पर्वतः वर्तते तस्य संस्तम्भयिता। पुनः निःशेष पीतो जित सिन्धुराजः आतापि वातापि इत्यादि दो असुरो आस्तां तौ तत्र प्रच्छन्नौ आस्तां समुद्रे। समुद्रमेव अगस्त्यः पीतवान् और पुनश्च समुद्रं त्यक्तवान्। अपरा अत्र कथा भवति, दीर्घाशा भवति, सा त्यज्यते। यत् एकः अस्ति स मांसस्य निर्माणं करोति स्म एकः राक्षसः। तब ब्राह्मणानां मांसं निर्माति अथवा किमपि निर्माति भोजयति। एवं करोति स एवं स दुराचारं निरन्तरं करोति। तो तस्य एकः भ्राता आसीत् मन्ये इल्वलः। तमेव कृत्वा मांसं पचति और ब्राह्मणान् भोक्तुं ददाति। तो तस्य मांसम् उदरे गच्छति। तदनन्तरं
स कथयति न मया विपरीतम् उच्यते विस्मर्यते किमपि आतापि वातापि एतो राक्षसौ आस्तां तेषामेव मांसं तत्र पच्यते और ब्राह्मणेभ्यः दीयते। तदनन्तरं इल्वलः मन्ये वदति यत् हे आतापे बहिः आगच्छ, हे वातापे बहिः आगच्छ। तो उदरं धृत्वा बहिः आगच्छन्ति, वरदानम् आसीत् आगच्छतः। तो अतः मृता भवन्ति अनेके। तो अगस्त्येन एतद् ज्ञातं, पश्चात् ज्ञातं यत् समुद्रे तौ प्रच्छन्नवस्थाः। तदनन्तरं समुद्रम् एव स पीतवान् और पश्चात् पुनः समुद्रं त्यक्तवान्। अतएव बाल्यकाले यदा उदरे व्यथा भवति, गैस्ट्रिक् भवति, भोजनं न पच्यते, तदा एकं मन्त्रं वदन्ति स्म, आतापि भक्षितो येन वातापिश्च महाबलः, समुद्रः शोषितो येन सोगस्त्यो शरणं मम। कि आज इतना मैं खा लिया हूँ, पच नहीं रहा है, तो वो अगस्त्य मेरे शरण। मसाला खाएगा तो पची ना। आतापि भक्षितो येन, आतापि भक्षितो येन वातापिश्च महाबलः, वातापिश्च महाबलः, समुद्रः शोषितो येन सोगस्त्यो शरणं मम, सोगस्त्यो शरणं मम। एवं कृत्वा पूर्वं तु शीघ्रमेव औषधं न लभ्यते, तब वृद्धाः मातरः भवन्ति एवं पितामहयः भवन्ति, तर्हि पौत्रस्य उदरोपरि एवं कृत्वा मन्त्रणं कुर्वन्ति स्म। तदनन्तरं किमपि निसरति उदरात्, वायुः निसरति अथवा यत् किञ्चित् भवतु तर्हि शान्तिः लभ्यते, एषा आसीत् प्रक्रिया। तदेव अत्र सूचयति, पौराणिकीं कथां पाठयति यत्र कालिदासः। निःशेषं पूर्वं पीतः पश्चात् उज्जितः सिन्धुराजः समुद्रः येन सः। पूर्वकाले इत्यादि सूत्रं वर्तते न, तेनैव अत्र समासः कि पूर्वं पीतः और पश्चात् उज्जितः त्यक्तः सिन्धुराजः। पुनः कदा शोषणादिकं पृच्छति तर्हि कस्य, तो अश्वमेधावभृतार्द्रमूर्तेः तस्य राज्ञः राजा किं करोति, अश्वमेध यज्ञं करोति। तस्वमेधावसाने स्नानं भवति, अवभृत स्नानं भवति। तो यदा अवभृत स्नानं करोति अश्वमेध यज्ञं कृत्वा, तदा तत्र तस्य समीपे अगस्त्यः आगच्छति, पृच्छति यज्ञान्त स्नानं सम्यक् कृतं न, यज्ञः निर्विघ्नः सम्पन्नः न, अहम् अस्मि, असुराः किमपि न करिष्यन्ति। तो प्रीत्या पृच्छति न तु भयेन। अगस्त्यः कुतः गृह्यति, प्रीतिः अस्ति, अगस्त्यस्य प्रीतिः वर्तते अत्र। तर्हि विन्ध्यस्य संस्तम्भयिता महाद्रेः विन्ध्यस्य संस्तम्भयिता निःशेष पीतोज्झित सिन्धुराजः अगस्त्यः अश्वमेधावभृतार्द्रमूर्तेः, अश्वमेधस्य अवभृतेन स्नानेन आर्द्रा वर्तते मूर्तिः शरीरं यस्य, तस्य अगस्त्यस्य सौस्नातिकः, प्रीत्या सौस्नातिकः भवति, प्रेम्णा सुस्नातम् इति पृच्छति। तो अगस्त्यस्य प्रीतिः अस्मिन् वर्तते। एतादृशः पाण्ड्यः वरः कुतः लप्स्यते इति तस्य माहात्म्यं प्रकटयति सा।
अस्त्रं हरादाप्तवता दुरापं अनेन राज्ञा लंकापतिः अपि रावणः यः वर्तते सोऽपि सन्धिं कृतवान् भीतः यतो हि अनेन राज्ञा हरात् दुर्लभम् अस्त्रं ब्रह्मशिरो नामकम् अस्त्रं प्राप्तम् तस् अयं पाण्ड्यः राजा तस्य जनस्थानस्य विमर्दं न कुर्यात्। जनस्थाने तत्र खरदूषणादयः वसन्ति स्म, आतङ्कवादिनः तत्र आतङ्कवादीनाम् अड्डा तत्र भवति। स विचारितवान् यत् अयं यः अस्ति सोऽपि शिवस्य भक्तः वर्तते, अहमपि अस्मि, अनेन तु भगवतः शिवात् ब्रह्मशिरो नामकं ब्रह्मास्त्रं प्राप्तं, तर्हि मया सह यदि विरोधः भविष्यति तो समीपे यत् वर्तते जनस्थानं खरप्रदूषणादीनां निवासस्थानं तस्य विमर्दम् अयं करिष्यति। अतः गतः भवता सह सन्धिः एव भवतु। सन्धिं कृत्वा गतः रावणोऽपि अस्मात् बिभेति। कथयति कि लङ्काधिपतिः, कः लङ्काधिपतिः तो जनस्थान विमर्द संधि, जनस्थानस्य विमर्दं विनाशं शङ्कितुं शीलं यस्य वर्तते स जनस्थान विमर्द संधि लङ्कापतिः पुरा पूर्वं सन्धाय सन्धिं कृत्वा प्रतस्थे लङ्कां पुनः गतः। कीदृशः स तो दृप्तः यः वर्तते, दर्पवान् वर्तते, तो दृप्तः कस्मात् कारणात् दृप्तः आसीत् इन्द्रलोकावजयाय। इन्द्रं जेतुं यदा रावणः प्रस्थितः आसीत् तदा अहं तु स्वर्गं गच्छामि, मम स्वर्गवासः न भवेत् तत्र। तो इन्द्रलोकावजयाय यः दृप्तः आसीत् सः सन्धाय गतः। तो केन तो हरात्, अत्र हारात् इति लिखितं वर्तते किन्तु अशुद्धम् अस्ति। तो हरात् शिवात् अस्त्रम् आप्तवता, अस्त्रं प्राप्तवता, अस्त्रं प्राप्तवता अनेन पाण्ड्येन सन्धिं कृत्वा लङ्काधिपतिः तत्र प्रतस्थे। पुनः अग्रे कथयति अनेन पाणौ विधिवत् गृहीते कि हे इंदुमती दक्षिणस्याः दिशः सपत्नी भव। दक्षिण दिशा की सौख बन जाओ। अयं दक्षिण दिशा, दक्षिण भारतस्य दक्षिण दिशा शासकः वर्तते अयं। तर्हि दक्षिणा दिक् वर्तते सा पूर्वा पत्नी यस्य अस्ति और त्वम् अपरा। तो दक्षिणस्याः दिशः सपत्नी त्वं भव। दक्षिणा दिक् कीदृशी अस्ति? रत्नानुविद्धार्णव मेखलायां, रत्नैः अनुविद्धः, रत्नैः संबद्धः विशिष्टः व्याप्तः यः वर्तते अर्णवः समुद्रः, स समुद्रः एव वर्तते मेखला रशना यस्याः तस्याः दिशः दक्षिणस्याः दिशः त्वं सपत्नी भव। या नायिका भवति तो मेखलां धारयति। तो दक्षिणा दिक्या वर्तते तो दक्षिणस्याः दिशः मेखला तु अयम् अर्णवः अस्ति। मेखलायां रत्नानि भवन्ति तो अर्णवेपि रत्नानि सन्ति। तो रत्नानुविद्धार्णवमेखलाया दक्षिणस्याः दिशः त्वं सपत्नी भव। कदा भव, कथं भव? तर्हि उच्यते
अनेन पाणौ विधिवत् गृहीते। विधिवत् अत्र वति प्रत्ययः वर्तते अर्हं तदर्हं विधिं यर्हति यदि विधिवत्। तो अनेन पाणौ विधिवत् गृहीते सति केन अनेन तो महाकुलीनेन, महानयं कुलीनः वर्तते। तो महाकुलीनेन अनेन पाणौ विधिवत् गृहीते त्वं सपत्नी भव। कीदृशी? गुरुवी मही इव। अस्य राज्ञः प्रथमा पत्नी वर्तते दक्षिणादि, द्वितीया पत्नी वर्तते पृथ्वी मही गुरुवी। गुरुवी अस्ति, स्थूला अस्ति, विशाला अस्ति सा। तो गुरुवी मही यथा सपत्नी अस्ति तथैव त्वं सपत्नी भव। माने दक्षिणस्याः दिशः सपत्नी यथा पृथ्वी अस्ति, मही अस्ति, तथैव त्वमपि एका सपत्नी भव। तो अनेन पाणौ विधिवत् गृहीते महाकुलीने महीव गुरुवी। पुनः किं किं करणीयम्? ताम्बूलवल्ली परिणतपूगा स्वेलालतालिङ्गितचन्दनासु अनेन राज्ञा सह त्वं रन्तुं रमणं कर्तुं प्रसीद। त्वं प्रसन्ना भव। अहं तु श्रान्ता अस्मि। अनेके राजानः त्वया त्वत्समक्षं वर्ण्यन्ते। केनचित् व्याजेन तान् त्वं त्यजसि। अतः प्रसीद, त्वं प्रसन्ना भव। अहं श्रान्ता श्रूयते न क्रियते। प्रसीद। कथं किमर्थं प्रसीद? रन्तुं प्रसीद। कुत्र? तो मलयस्थलीषु। मलयाचलः वर्तते तो मलयस्य स्थली स्थल्यः या सन्ति। स्थली भवति अकृत्रिमा भूमि, प्राकृत भूमि, और स्थला भवति तत्र कृत्रिमा भूमि। एतत् स्थलं यदस्ति तदस्ति स्थला। तो अत्र वदति मलयस्य स्थलीषु, मलय पर्वतस्य स्थलीषु रन्तुं त्वं प्रसीद। तो मलयस्थल्यः कीदृश्यः सन्ति? तमालपत्राणि एव आस्तरणानि। आस्तरणानि यासु यासां तासु स्थलीषु। तत्र तमालपत्राणि बिष्टरस्य कार्यं, शय्यायाः कार्यं कुर्वन्ति। पुनः कीदृशीषु? तो ताम्बूलवल्ली परिणद्ध पुंगासु। ताम्बूलवल्ली भवति, पान इत्यादि नागवल्ली उच्यते। पान जिसको कहते हैं, तो पान की लता से लिपटे हुए जो है एक सुपारी के पेड़ जो होते हैं जिसमें, तो ताम्बूलवल्ली भी परिणद्धाः सन्ति, परिवृताः सन्ति। पूगाः माने पूग वृक्षाः, पूगी फल वृक्षाः यासु तासु मलयस्थलीषु। पूगम् इति यदि उच्यते तदा फलं भवति। पूगः इति उच्यते पुल्लिङ्गे तदा भवति वृक्षः। यथा आम्रः इति वृक्षः अस्ति, आम्रम् इति फलं वर्तते। यतोहि फलाल्लुक् इति सूत्रं वर्तते, प्रत्ययस्य लुक् भवति। तो आम्रं फलम्, आम्रः वृक्षः, तथा पूगः वृक्षः, पूगं फलम्। तो अत्र वृक्षः एव ग्राह्यः, यतोहि ते वृक्षाः ये सन्ति ते ताम्बूलवल्लीभिः परिवृताः सन्ति। ताम्बूलवल्लीभिः नागवल्लीभिः परिणद्धाः परिवृताः सन्ति। पूगाः मने पूग नामकाः वृक्षाः यासु तासु और येला लता लिंगित चंदनासु। चंदन वृक्षाः ये सन्ति ते एला लताभिः आलिंगिताः सन्ति, परिवृताः सन्ति। तो एला लताभिः
इला लता है माने इलायची लता है। हाँ, इलायची की लता लता। है। एला एला इलायची भवति, एला महिला इत्यादि भवति। चंदन के पेड़ों में एला की लता लिपटी हुई है। हाँ, चंदन के पेड़ों में एला, हाँ माने इलायची की लता लिपटी हुई है। और तांबूल की बल्ली लिपटी हुई है इसमें, सुपारी के पेड़ में। और बिछावन भी तैयार है वहां पर। अब ये उद्दीपन विभावासन तांबूल बल्ली स्त्री अस्ति, तो स्त्री भी निरंतरम परिवृता भवन्ति पूगवृक्षा। एवं एला लता है कि स्त्रियः सन्ति, स्त्रीत्वं तत्र वर्तते, तो ता भी परिवृताः सन्ति चंदन वृक्षाः, चंदनाः, चंदन वृक्षाः सन्ति। तो तत्र सर्वे माने संयुक्ताः सन्ति। तथैव अयमेव इदानीं वियुक्तः वर्तते। तो अत्र इदानीं यत् अस्ति लताः न जाता, दक्षिणादिक् तु एका अस्ति, दक्षिणादिक् द्वितीया वर्तते मही। यदि तृतीया त्वं भवसि तदा अयमपि राजा लता भी परिवृतः भवति। इदानीं तु लताभ्याम् अस्ति, महिलाभ्याम् अस्ति, अतः प्रसीद अस्य जीवनं सफलय अयमपि इदानीं पूगवत् एवं चंदन वृक्षवत् बहवी परिवृतः भवेत्। तो तांबूल बल्ली परिणत पूगा सेलावतारिणी चंदनाशु शाश्वत निरंतरम। अयम राजा श्याम बपु अस्ति। इंदीवरश्याम तनुः नृपोषो इंदीवरणं वर्तते नीलकमलम। तो नीलकमलम इव श्यामा वर्तते, श्यामवर्णा वर्तते तनुः यस्य सः अयं नृपः अस्ति। त्वं कीदृशी अस्ति? तो रोचना गौर शरीरे अस्ति। रोचनावत् गौरवर्णा वर्तते शरीरे यष्टि, यष्ट्याकारा तन्वी, तनुः यस्या वर्तते। तो रोचना वत् गौरी वर्तते शरीरे यष्टि, यस्या सा त्वं त्वमसि। एकः अस्ति श्यामः, श्यामवर्णः, त्वं तु गौरवर्णः। तो द्वयोः यदि संयोगः भवति श्यामस्य एवं गौरस्य, तदा अपूर्वः कश्चन भवति, नवीनः तत्र वर्णः प्रकटितः भवति। अतीव रमणीयः, यथा बिहारी सत्सही अस्ति न, तत्र अस्ति कि यत् मेरी भव बाधा हरो राधा राधरी सोय, जासन की झाई परे श्याम हरित दिति। तो श्यामः श्यामः अस्ति, राधा अस्ति, गौरी, तो हरित वर्णः स संपद्यते। तत्त्वं गौरवर्णा एष च वर्तते श्यामवर्णः। तर्हि अन्योन्य शोभा परिवृद्धये वाम योगः अस्तु। वाम मने युवयोः योगः अस्तु अन्योन्य शोभा परिवृद्धये, परस्परस्य शोभायाः परिवृद्धये वर्धनाय। अनेन तव शोभा भविष्यति, पुनश्च अनया तस्य शोभा भविष्यति। तो कथं भक्ष्यात्? तत्तडित् तोयदयोः इव। तडित् विद्युत् अस्ति एवं तोयदः अस्ति मेघः। तर्हि विद्युन्मेघयोः योगः यथा परस्परस्य शोभां जनयति। विद्युत् निराश्रया स्थातुं न शक्नोति। विद्युतः आश्रयः वर्तते मेघः। विद्युतः मेघस्यैव उत्संगे स्वविलासं प्रदर्शयितुं शक्नुवन्ति। एवं मेघः अपि तदेव प्रकाशते, शोभते, यदा
तडित् योगः भवति। यथा मेघस्य विद्युतश्च योगः भवति तथैव तव अस्य च योगः भवतु। एतेन समबलयोः समानयोः यः भवति सम्बन्धः स प्रशस्तः भवति, चिरस्थायी भवति। अतः युवयोः एष सम्बन्धः भवतु। श्वशुर्विदर्भाधिपतेस्तदीयो लेलेतरं चेतस्योऽकस्य किन्तु विदर्भाधिपतेः स्वसुः, स्वश्री शब्द अस्ति। विदर्भ के राजा की बहन के मन में उपदेश नहीं प्रवेश किया। तो विदर्भाधिपते स्वसुः भगिन्या तदीयः मने तदीयः अस्य विग्रह भविष्यति तस्याः सुनन्दायाः। तस्याः इयं यः उपदेशः अस्ति उपरि उक्तः स चेतसि अंतरं न लेभे, चेतसि अवकाशं न लेभे, अवकाशं न प्राप्तवान्। तो अत्र उपमा दीयते कथं यथा चन्द्रस्य अंशुः, चन्द्रस्य किरणः अरविन्दे अंतरं न लभते। चन्द्रस्य किरणः यः वर्तते स कमलपुष्प मध्ये न प्रविशति, यतोहि पुष्पे सूर्यस्यैव किरणः प्रवेष्टुम् अर्हति, सूर्यः एव तस्य बन्धुः वर्तते। अतः दिवाकरादर्शनबद्धकोशे दिवाकरस्य सूर्यस्य अदर्शनेन बद्धः वर्तते कोशः, यस्य तस्मिन् अरविन्दे नक्षत्रनाथांशु इव, नक्षत्रनाथस्य चन्द्रस्य अंशुः यथा प्रवेशं न लभते, अंतरं न लभते, तथा सुनन्दायाः उपदेशः अंतरं न प्राप। अब आ रही है समीप में। ऐसा प्रसिद्धं वर्तते संचारिणी इदं तु पद्यं स्पष्टम् अस्ति। अत्र नरेन्द्र मार्गाट्टः पुनश्च वर्तते अत्र पतिंबरा सा पतिंबरा इंदुमती यम यम व्यतीयाय यम यम विक्रम्य गतवती अग्रे गतवती। तो यम यम व्यतीयाय तो सा कीदृशी अस्ति इंदुमती, सा वर्तते दीपशिखा इव, दीपप्रभा इव वर्तते। तत्रापि कीदृशी दीपप्रभा, तर्हि संचारिणी, सम्यक् चरितुं शीलं यस्याः सा। तो संचारिणी वर्तते, दीप संचारिणी या दीपशिखा भवति, तया अत्र उपमीयते पतिंबरा एषा इंदुमती। अत्र संचारित्वं यदस्ति, संचरणं स साधारण धर्मः अस्ति उपरि। तो संचरणं साधारण धर्मः अत्र वर्तते। दीपशिखापि संचरति, एषापि संचरति। तर्हि पतिंबरा सा संचारिणी दीपशिखा एव पतिंबरा सा यं व्यतीयाय।
पुनः अपि संचारिणी दीपशिखा भवति दिनेपि क्वचित्, किन्तु अत्र कथयति रात्रौ, रात्रौ ही दीपशिखा अत्यन्तं प्रकाशते। तो रात्रौ संचारिणी दीपशिखा इव पतिंबरा सा इंदुमती यम यम व्यतीयाय व्युत्क्रम्य गतवती सह सह भूमिपालः यत् तदोः नित्यः सम्बन्धः भवति, यत् शब्द निर्दिष्टः तत् शब्द निर्दिष्टश्च पदार्थः एक एव भवति। तो सह सह भूमिपालः विवर्ण भावं प्रपेदे, माने विवर्णस्य भावं विवर्णतां प्राप। विकृतः वर्णः यस्य स विवर्णः और विवर्णस्य भावः विवर्णता अथवा भाव इति आतं, तो विवर्ण भावं प्रपेदे। तो स स इति पदेन बोध्यः यः वर्तते राजा, स राजा अत्र उपमीयते नरेन्द्र मार्गाट् इव। नरेन्द्र मार्गाट्, नरेन्द्र मार्गः भवति राजमार्गः, विस्तीर्णः यः भवति राजमार्गः। तत्र अट्टः भवति, अट्टः विशालं भवनं भवति। अट्टः इति गृहभेदः लिख्यते, प्रासादः। तो प्रासादः यथा अग्रे गच्छति दीपशिखा, तर्हि अग्रे वर्तमानः प्रासादः प्रकाशितः भवति, और पुनः दीपशिखायाः पश्चात् यः वर्तते प्रासादः स विवर्ण भावं प्राप्नोति। तो एवं संचारिणी इंदुमती यम यम राजानं व्यतीत्य गच्छति, तत्र पूर्वं ये विद्यमानाः सन्ति ते विवर्ण भावं प्राप्नुवन्ति नरेन्द्र मार्गाट् इव। नरेन्द्र मार्ग राजमार्ग स्थित प्रासाद इव। तो विवर्ण भावम् इत्यनेन विषादः जातः, मुखे कालिमा आगता, निराशा ते संपन्ना, तो निराशता एवं तत्र बभूव। तो अत्र तु होपलेस, समीचीनः शब्दः। अत्र तु के विवर्ण भावं प्राप्ताः इति तु निर्दिष्टम्, किंतु प्रकाशितः कहा जाता है अग्रे, तत्तु न उक्तं, तत् व्यंजनया उच्यते। अतः परम पांड्यात् परम कश्चित् एकः एव अवशिष्टः अग्रे वर्तते। तो अग्रे सा न गमिष्यति, स तु प्रकाशितः एव भविष्यति। तो पश्चाद्वर्तिनः ते एवं जातः। तस्यां रघोः सूनुरुपस्थितायां प्रणीतमाने समाकुलो भावेतरः संशयस्य बाहु इदानीम् उपदिष्टः अयः अपि पश्यति, सर्वे तु विवर्णभावं गच्छन्ति। इदानीं मदीया परीक्षा वर्तते, मम किं भविष्यति? तर्हि रघोः सूनुः समाकुलो भूत्, व्याकुलः भूत् रघोः सूनुः। कदा? तो तस्याम् उपस्थितायां, तस्याम् इंदुमत्यां समीपम आगतायां उपस्थितायां सत्यां स समाकुलः भूत्, व्याकुलः भूत्। किं विचित्य? वृणीत मां न, एषा मम वर्णं करिष्यति अथवा न करिष्यति। तो यावत् स समाकुलः भवति तदानीमेव तस्य वामः बाहु स्फुरति। कालिदासस्य नायकः यः भवति तस्य वामः बाहु स्फुरति। विज्ञानशाकुन्तले पश्यति तस्य बाहु कुतः फलविहास्य इति। तो अत्रापि वामः बाहु अत्र दक्षिण बाहु अस्ति। तत्र कः बाहु अस्ति? दक्षिणा बाहु, दक्षिणा। स्त्रियाः वामः यः अस्ति स शुभः अस्ति। तो वामात् इतरः वामेतरः बाहु अस्य संशयं
नुनोद दूरीकृतवान् कथं तो केयूरबन्धोच्छ्वसितैः केयूरस्य यत् बन्धनम् आसीत् तत् शिथिलं जातं यतोहि बाहौ कम्पः जातः तो कंपेन केयूर बंधनम यदासीत् केयूर ग्रंथि या आसीत् सा शिथिला जाता और पुनः पुनः शैथिल्यं जातम् अतएव लिखति उच्छ्वसितेन न तु एक वचनेन उच्छ्वसितेन पुनः पुनः ग्रंथि तत्र शिथिला भवति तो केयूरस्य यः बन्धनं तस्य उच्छ्वसितैः पुनः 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 शिथिली भवनैः स वामेतरः यः बाहुः अस्ति स वामेतरः बाहुः तस्य संशयं नुनोद तं प्राप्य सर्वावयवानवद्यं व्यावर्ततान्योपगमात् कुमारी तर्हि एवं जातं सा लक्ष्यं प्राप्तवती तो तं प्राप्य सर्वावयवानवद्यं व्यावर्तत अन्योपगमात् कुमारी कुमारी या अस्ति सा अन्यस्य पार्श्वे उपगमात् अन्यस्य समीपगमनात् विशेष रूपेण आवर्तत अन्यस्य समीपं सा न गतवती और बचे थे हाँ अन्य में अवशिष्ट था तो मन्ये अग्रे सन्ति एतेन प्रतीक्षमाणा मन्ये वस्तुतस्तु स अजः यः अस्ति स तो महार्घे सिंहासने उपविष्टः अस्ति न पूर्वम् उक्तम् अन्ये राजानः ततः यतः सन्ति तो एवं कृत्वा गच्छति तर्हि अत्र उपविष्टः वर्तते अजः अग्रेपि भवेयुः तत्र एव हाँ तो एवं गच्छति तर्हि तत्र तं प्राप्य सर्वावयवानवद्यं सर्वैः अवयवैः यः अनवद्यः अनिन्द्यः निर्दोषः यः आसीत् अथवा अनवद्याः सन्ति सर्वे अवयवाः यस्य निर्दोषाः सन्ति करचरणादयः सर्वे अवयवाः यस्य तं तो अस्मिन् विग्रहे शंका भविष्यति यत् बहुव्रीहि समासे सप्तमी विशेषणे बहुव्रीहो इत्यत्र विशेषणवाचकस्य शब्दस्य प्रयोगः पूर्वं भवति यथा पीताम्बरः भवति पीत शब्दः अम्बर शब्दस्य विशेषणम् अस्ति अम्बर पीतः इति न भवति तर्हि बहुव्रीहि समासः यदि क्रियते तर्हि अनवद्य सर्वावयवम् इति पाठः भवेत् तर्हि बहुव्रीहि यदि न स्वीक्रियते तर्हि सर्वावयवैः अनवद्यं निर्दोषम् इति विग्रहः कर्तव्यः अथवा वाहिताज्ञादिषु इत्यादि एवं यदि स्वीकर्तुं शक्यते यद्यपि स आकृतिगणः नास्ति किन्तु कथञ्चित् स्वीकर्तुं शक्यते तो बहुव्रीहि अपि भवति अर्थात् अजस्य कस्मिंश्चित् अवयवेपि कश्चन अपि दोषः काचिदपि न्यूनता नासीत् अत्र दृष्टान्तालङ्कारः दृष्टान्तः दीयते इदानीं यावत् उपमा आगच्छति एवं उत्प्रेक्षा आगच्छति तर्हि कथयति अपावर्तत कथं तो षट्पदानां भ्रमराणाम् आली या वर्तते सा यदा प्रफुल्लं सहकारं प्राप्नोति प्रफुल्लं सहकारम् अतिसौरभम् आम्रम् एत्य वृक्षान्तरं न काङ्क्षति न इच्छति अत्र पूर्ववाक्यार्थः यः वर्तते अपरः वाक्यार्थः यः वर्तते तत्र द्वयोः वाक्यार्थयोः अत्र बिम्ब प्रतिबिम्ब भावः स्वीकरणीयः षट्पदाली वर्तते षट्पदाली सदृशी अस्ति इंदुमती एवं प्रफुल्ल सहकार सदृशः वर्तते अजः
एवं वृक्षांतरा गमनम एवं च राजांतरा गमनम उभयत्र समानम एव वर्तते। तो वृक्षांतरा गमनम अपि भिन्नम वर्तते एवं राजांतर प्रापणम अपि भिन्नम एव वर्तते। तो सर्वेषाम् अत्र उपमानोपमेय साधारण धर्माणाम् अत्र प्रतिबिंबनम वर्तते। तो बिंब प्रतिबिंब भाव भवति, पदार्था भिन्नाः भवन्ति किंतु पदार्थेषु सादृश्यं कश्चित् भवति। षट् पदाली या वर्तते पुनः इंदुमती वर्तते। तो अनयोः द्वयोः किं सादृश्यं स्यात्, केन धर्मेण सादृश्यं स्यात्। तो षट् पदाली तु कृष्णा भवति। तो कृष्ण धर्मेण तु सादृश्यम् अत्र न ग्रहीतुं शक्यते। इंदुमती तु कृष्णा नास्ति, गौरांगी वर्तते। तर्हि षट्पदाल्यां स्त्रीत्वं वर्तते एवं गुणज्ञतापि वर्तते। यदा सहकारं प्रति गच्छति तो सहकारं विहाय पुनः अन्यत्र सा क्वचिदपि न गच्छति। एवं विवेकवती षट्पदाली अपि वर्तते। षट्पदाली स्त्री वर्तते, स्त्रीत्वं तत्र वर्तते। इंदुमत्यामपि स्त्रीत्वं अत्र वर्तते। पुनः सहकारः यः वर्तते स अतिसौरभः भवति। तथैव स राजा यः वर्तते अजः स सौरभवान् यशस्वान् यशस्वी स वर्तते। सहकारेऽपि पुंस्त्वं भवति, अजेऽपि वर्तते पुंस्त्वम्। अत्र बहवः विचाराः कर्तुं शक्यन्ते, अन्ये कृताः सन्ति। यत् सहकारः यः अस्ति स शब्दः अस्ति न, तो शब्दनिष्ठं पुंस्त्वं वर्तते। और यदि अर्थनिष्ठम् अपि यदि स्वीक्रियते तो सहकार शब्दवाच्यः यः वर्तते वृक्षः आम्रः तत्र तु लौकिकं पुंस्त्वं तु नास्ति एव। तत्र व्याकरणशास्त्रसम्मतं गुणोपचयरूपं यत् वर्तते पुंस्त्वं तदेव स्वीकरणीयम्। तर्हि तो अत्रापि पुंस्त्वं भिन्नम्। अजे यत् पुंस्त्वं वर्तते तत्तु लौकिकं वर्तते। तर्हि किं करणीयं? तो मन्ये द्वयोः पुंस्त्वयोः सहकारनिष्ठ पुंस्त्वस्य अजनिष्ठ पुंस्त्वस्य च पुंस्त्वत्वेन अभेदान्वयः आलंकारिकैः स्वीक्रियते। तो अभेदान्वयः अत्र तथा एवं भवितुम् अर्हति। तो अत्र दृष्टान्तालंकारः वर्तते। ठीक है। तो तं प्राप्य सर्वावयवानवद्यं व्याहृततान्योपगमात् कुमारी प्रफुल्लं सहकारमेत्य वृक्षान्तरं काङ्क्षति पठनादि। धन्यः वयं गुरुचरणानां पाठनेन कथं होराद्वयं ज्ञातमिति केनापि न ज्ञातम्। एतादृशः महान्तः अस्माकं गुरुवार्थ विराजन्ते। एतेषां पुनः पुनः अहं धन्यवादं करोमि। अन्ये च अत्र गुरुवः सन्ति। इदानीं झा महोदयः चायपानान्तरं पाठयिष्यन्ति। अतः 15 निमेषात्मकः विरामात्र वर्तते। चायं तत्र बहिः अस्ति, पुनः पीत्वा आगच्छामः। केवलं दिनद्वयमवशिष्टमस्ति। कष्टं सोढ्वा अत्र अरे सब गुरुजी इंद्रवती का विवाह होगा तो कुछ खाने पीने को मिलेगा। विवाह